ଟିକେ ଲୋକ ରହୁନ ଟିକେ। ଆଜ୍ଞା, ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। वायवस्ता देवो वस्ता विदप्रारपायतो श्रेष्ठतम य कर्मणे आप्यायध्वमग्न्या इन्द्राय वागं प्रजावतीरणमेव आयकमाः समीनाग्निन्दो वस्यता घृतैर्बोधायता तीथिम् आस्मिन् हवियाजुहोतन सुसमिद्धाय शोचिषे घृतं तीव्रं जुहोतन अग्नये जातवेदसे तं त्वा समितवेरङ्गिरो घृतैर्नो वर्धयामसि बृहर्षोचाय विष्ट्य अग्निर्ज्योतिषं त्वा वायुमते प्राणो भवतीम् स्वर्ग्यागो स्वर्गाय पदधाम्या स्तुतिं मधुमते मधुमता सृजामि सद्गो सोमेन प्रवर्तमूल ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। चेदस्य परणानि जस्तं वेद स वेदवेत् अधस्त उरदं प्रसुतान्त शाखा गुणः प्रवर्धाभ्यसया प्रवाला अधस्तमूलानि नु सन्ततानि कर्मानुबन्धेन मनुष्य लोके न रूपमस्य मूलम् असङ्गशस्त्रेण दृढेन चित्वा तथा पदं तं तरिमां गीताभ्यं यस्मिन् गता न निर्वन्ति भूय त्वमेव चार्धं पुरुषं प्रवत्ते यथा प्रभोति प्रसुतात्पुराणि निर्माणमोहं जितसङ्गदोषाद्यावनित्या विनिमूर्तकामा दुन्देव मुक्त दुःखसङ्गे गच्छन्ति मूढा पदमभयन्तात् न तद्भाषते शोचनसङ्को न पावक यद् गत्वा नो निर्वन्ति तद्धामं परमं मम ममेवासो जीवलोके जीवभूता सनातना मनसष्ट्राण इन्द्रियाणि प्रकृतिष्ठानि गच्छति शरीरं दववाप्नोति गच्छ कृत्वा मतेश्वर प्रेदुवितानि सञ्जाते वायुर्गन्धानि निवासया स्तोत्रं चक्षुष्वसनं च रसनघ्राणमेव च अधिष्ठाय मनष्टाय विषयानुस्पशेवते उत्क्रान्तं मुञ्जनं वा विभुञ्जानं वा गुणानितं विमूढाना न पश्यन्ति पश्यन्ति विज्ञानचक्षुषा तदन्तदोगनश्चैन्न पशदागमस्मृतं रत्नगोगनाम पञ्चदशोऽध्यायः। श्रीकृष्णार्पणमस्तु। ॐ कृष्णाय वासुदेवाय देवकीनन्दनाय च कृष्णभगवाराय गोविन्दाय।